अथ निर्भावागमस्थलम् व्यतिरेकात् स्वरूपस्य भावान्तरनिराकृतेः भावो विकारनिर्मुक्तो निर्भावागम उच्यते अहं ब्रह्मेति भावस्य वस्तुद्वयसमाश्रयः एकीभूतस्य चिद्व्योम्नि तदभावो विनिश्चितः एकभावनिरूढस्य निष्कलङ्के चिदम्बरे क्व जातिवासनायोगः क्व देहित्वं परिभ्रमः शून्ये चिदम्बरे स्थाने दूरे वाङ्मनसाध्वनः विलीनात्मा महायोगी केन किं वापि भावयेत् अविशुद्धे विशुद्धे वा स्थले दीप्तिर्यथा रवेः पतत्येवं सदाद्वैती सर्वत्र समवृत्तिमान् न बिभेति जरामृत्योः न क्षुधाया वशं व्रजेत् परिपूर्ण निजानन्दम् समास्वादन् महासुखी कुतो भावः कुतश्चित्तम् कुतः संकल्पवासना निस्तरङ्गे चिदम्बोधौ विलीनस्य महात्मनः इति निर्भावागमस्थलम्।